दशकं 26 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीहरये नमः। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराज त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामं कुम्भोद्भूते संवृतक्रोधभार स्तब्धात्मा त्वं हस्तिभूयं भजेति शत्वाथैनं प्रत्यगात्सोऽपि लेभे अस्थिध्रत्वं त्वत्स्मृतिव्यक्तिधन्यं दुःखाबोधे मध्यभाजित्रिकूटे क्रीडन् शैले यूतपोऽयं वशाभिः सर्वाजन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः। स्वेन स्तेम्ना ध्रुव्यदेशत्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तःसरस्यां यूतैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्धेवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनम् अस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानां त्वत्सेवाया वैभवादुर्निरोधं युध्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्रसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोऽन्वगाधीत्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाथे सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् अस्तीन्द्रं तम् हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यधारिः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं दिश्चिन्यं विष्णु पाहि वातालयेश। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।